व्याख्यां मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः सर्वेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। यथा प्रतिपादितं यत् स्वरूपाणाम् एक शेष एक विभक्तो इति विषये पंचपक्षाः भवन्ति। पंचसु पक्षेषु तत्र कः पक्षाद्यायान् इति विषये पंचमः पक्षः भगवता भाष्यकारेण समर्थितः। अपरेपि पक्षाः भाष्यकारेण समर्थिताः सन्ति न वा इति विषये तत्र भाष्यकारः पुनः अग्रे विचारयति। अत्र तृतीय पक्ष विषये चिन्तयति भाष्यकारः यत् तृतीयः पक्षोऽपि भवितुमर्हति न वा। अथ अनेन पक्षेण अर्थस्य विभक्त्यन्तानाम् एकशेषः, अर्थात् अयमपि पक्षः भवितुमर्हति यथा प्रातिपदिकानाम् एक शेषः। तत्र पुनः स्मारयामि पंचसु तत्र पक्षाणां विषये पंचानामपि पक्षाणां विषये यत् के पक्षाः पूर्वं सन्ति ये तत्र यत्र चर्चा भवति तर्हि प्रथमः पक्षः यः वर्तते सः कीदृशः इति पूर्वं तत्र विषये चिन्त्यते। अत्र प्रथमः पक्षः भवति यत् एकविभक्तौ अत्र समरसमान विभक्तौ परतः एकशेषः भवति। अयं पक्षः प्रथमः पक्षः कथितः। द्वितीयः पक्षः तत्र भवति पूर्वं द्वन्द्वसमासः पश्चात् एकशेषः इति द्वितीयः पक्षः। तृतीयः पक्षः द्वन्द्वसमासस्य प्राप्तौ समासे च अकृते तादृश विभक्त्यन्तानाम् एकशेषः इति तृतीयः पक्षः। चतुर्थः पक्षः तत्र द्वन्द्वस्य प्राप्तिरेव नास्ति, पृथक् सर्वेषां विभक्त्यन्तानाम् एकशेषः इति चतुर्थः पक्षः। पंचमः पक्षः तत्र भवति प्रातिपदिकानाम् एकशेषः। एते पंचपक्षाः प्रदर्शिताः सन्ति। तत्र विभक्त्यन्तानाम् एकशेषः इति विषये पक्षद्वयम्। तत्र तृतीयः यः पक्षः असमासे तत्र समासस्य प्राप्तौ अकृते च समासे यद् विभक्त्यन्तानां शेषः सः तृतीयः पक्षः। पृथक् सर्वेषां विभक्त्यन्तानाम् एकशेषः इति तत्र चतुर्थः पक्षः। तो तृतीय पक्षस्य विषये समासस्य प्राप्तौ अकृते च समासे तेषां विभक्त्यन्तानाम् एकशेषः इति यः पक्षः तस्मिन् पक्षविषये एव भाष्यकारः चिन्तयति। सः कथयति अथ अनेन पक्षेण अर्थः विभक्त्यन्तानाम् एकशेषः
अर्थात समासस्य प्राप्तौ कृते च असमासे विभक्त्यन्तानां यः एक शेषः तृतीयः पक्षः सोऽपि स्वीकर्तुं शक्यते। बाढम् अर्थः भवतु न, तस्य प्रयोजनं भवितुमर्हति, किन्तु प्रश्नः भवति किं वक्तव्यमेतत्, अर्थात् इत्थं वक्तुं शक्यते। तत्र प्रश्नः भवति पूर्वम् इति यत् तृतीयः पक्षः यत् वर्तते यत् अकृते समासे समासस्य प्राप्तौ समासे कृते विभक्त्यन्तानाम् एक शेषः इति यः पक्षः भवद्भिः कथितः, तत्र सः पक्षः कथं भवति? कया रीत्या भवति? तत्र एवं वर्तते यत् तेष्य पुनर्वसो नक्षत्र द्वंद्वे बहुवचनस्य द्विवचनं नित्यम् इति सूत्रात् तत्र द्वन्द्वस्य अनुवृत्तिर्भवति। तादृशसमासं मत्वा अत्र अकृते समासे समासे कृते वा एवं पक्षद्वयं तत्र उपस्थापितम्। अतः तस्य विषये प्रश्नः भवति किं वक्तव्यमेतत् यत् अकृते समासे विभक्त्यन्तानाम् एक शेषः भवति इति अयं पक्षः यः वर्तते तदर्थं तस्य पुनर्वसो नक्षत्र द्वन्द्वे इति द्वन्द्व समासस्य अनुवृत्तिं विधाय एतस्य सूत्रस्य तादृशः अर्थः करणीयः वा? उच्यते नहीं। कथम अनुच्यमानं गम्यते? यदा तया रीत्या अत्र अर्थस्य अभिधानं सूत्रस्य न क्रियते तर्हि कथम एवं भूतः अर्थः सूत्रस्य भवितुमर्हति? कथम अनुच्यमानं गम्यते? उच्यते एतदपि एतेनैव अभिहितं सूत्रेण स्वरूपाणाम् एकशेषे विभक्तौ। अर्थात अयमपि सूत्रार्थः अनेनैव सूत्रेणैव कथ्यते। एतेनैव अभिहितं सूत्रेण स्वरूपाणाम् एकशेषे विभक्तौ। कथं कथ्यते? अत्र एक विभक्तौ इति सूत्रे लिखितमस्ति। भाष्यकारः कथयति नेदं पारभाषिक्या विभक्तेर्ग्रहणम्। पारिभाषिकी विभक्ति संज्ञा विभक्ति का भवति? पारिभाषिकी भवति विभक्तिश्च सुप्तिगौ विभक्ति संज्ञौ स्तः सुपः सुपाम तिंगाम च विभक्ति संज्ञा भवति इति पारिभाषिकी विभक्ति संज्ञा। सा विभक्ति संज्ञा अत्र न गृह्यते। तर्हि कीदृशी विभक्ति संज्ञा अत्र गृह्यते? उच्यते अन्वर्थग्रहणम्। अर्थात विभक्ति शब्दस्य यः व्युत्पत्ति लभ्यः अर्थः सः अत्र गृह्यते। कः विभक्ति? तत्र अर्थात विभज्यते इति विभक्ति। अतएव अनर्थग्रहणे विभागः विभक्ति। भावे घय विपूर्व भज धातोः भावे घय कृते सति तत्र विभाग शब्दः निष्पद्यते। तस्य भावार्थ कथनाय अत्र विभागः इति व्युत्पादनाय पदं दत्तं वर्तते। अतः विभज्यते इति विभक्ति। अत्र विपूर्व भज धातोः इत्यन् प्रत्ययः भावे भवति। विभक्ति अर्थात विभागः। एक विभागे यानि स्वरूपाणि दृष्टानि तेषाम् एक शेषः भवति इति सूत्रार्थः तत्र जायते। अत्र विभाग शब्देन कस्य ग्रहणं स्यात्? यतो विभागा विभक्ति एक विभागे यानि स्वरूपाणि तेषाम् एक शेषः इति तु भाष्ये प्रतिपादितम्।
किंतु एतत् प्रतिपादनं स्पष्टं न भवति। विभाग इति शब्देन कस्य ग्रहणं स्यात्? एतस्मिन् विषये कैयटः प्रतिपादयति सम्यक्तया। कर्मादिकारकम् इह विभक्ति शब्देन उच्यते। अत्र कारकाणि उच्यन्ते विभक्ति शब्देन, तेषां तैरेव विभागः भवति। अत्र प्रथमा विभक्ति, द्वितीया भक्ति, तृतीया, चतुर्थी, पंचमी, षष्ठी, सप्तमी एवं कर्तृकर्म करण संप्रदान अपादान अधिकरण एवं भूतानि कारकाणि, एतानि कारकाण्येव विभक्ति शब्देन उच्यते। तेन हि प्रातिपदिकार्थः विभागेन अवस्थाप्यते। यतो हि कारकेण एव प्रातिपदिकार्थः विभागत्वेन स्थाप्यते। तत्र एकस्मिंश्चित् कारके विवक्षिते तन्निमित्ततया विभक्त्या तत्र विधानं भवति विभक्त्याः। एवं एक विभक्त्यन्तानां स्वरूपाणामेक शेषः इति तस्य सूत्रस्य अर्थः सिद्ध्यति। विभागो विभक्तिः एवं रीत्या तत्र अन्वर्थ विभक्ति ग्रहणेन अत्र एतस्मिन् पक्षे यः पूर्वम् आक्षेपः सञ्जातः, यतो हि पूर्वं सर्वे पक्षाः दूषिताः, तो अत्र तृतीये पक्षे ये दोषाः दत्ताः सन्ति तेषां यावन् निराकरणं न स्यात् तावत् सः पक्षः स्वीकृतो न भवेत्। अतएव भाष्यकारः तत्र ये दोषाः पूर्वं दर्शिताः तेषां समाधानं विधातुम् अत्र वदति। ननु चोक्तं कश्चित् वचनलोपः द्विवचन बहुवचन विधिः द्वन्द्व प्रतिषेधश्च। तत्र तस्मिन् पक्षे एते दोषाः तत्र दत्ताः सन्ति। प्रथमः दोषः वर्तते तत्र असमासे वचनलोपः। चेत् तत्र समासः न स्यात्। समासः तु प्रातिपदिक संज्ञा भवति, सुपोधात् प्रातिपदिक अत्र लोपः भवति, तस्य वचनलोपः न स्यात्। द्वितीयः दोषः दत्तः आसीत् द्विवचन बहुवचन विधि। द्विवचन बहुवचनानि विधेयानि वृक्षस्य वृक्षस्य वृक्षौ वृक्षस्य वृक्षस्य वृक्षाः इति द्विबहुवचन विधि न सिद्ध्यति। द्वन्द्व प्रतिषेधस्य द्वन्द्वस्यापि प्रतिषेधो वक्तव्यः। वृक्षस्य वृक्षस्य वृक्षौ वृक्षस्य वृक्षस्य वृक्षाः अत्र चार्थे द्वन्द्वः हि द्वन्द्वः प्राप्नोति, तस्य प्रतिषेधः वक्तव्यः। तो एते त्रयः दोषाः तत्र दत्ताः आसन्, तेषां निराकरणमपि करणीयम्। अत्र उच्यते नैष दोषः, एते दोषाः न भवन्ति। यत्तावत् उच्यते कश्चित् वचनलोपः द्विवचन बहुवचन विधि, तत्र प्रथमौ द्वौ दोषौ। वचनलोपः अर्थात् वचनलोपः न प्राप्नोति, द्विवचन बहुवचन विधेः तत्र तस्य विषये तत्र विचारः करणीयः। यत्र द्विवचन बहुवचन विधिः अत्र प्राप्नोति तस्य निषेधः करणीयः। एतस्मिन् विषये अनयोः उभयोः समाधानं वदति भाष्यकारः अनेन वार्तिकेन। सः विवक्षायाम् एकशेषः, यतो हि द्वन्द्वः तत्र सः विवक्षायां भवति। तर्हि द्वन्द्व प्राप्ति योग्यता यस्मिन् वाक्ये भवति तत्रापि सह विवक्षायाः स्थितिर्भवत्येव। चेत् सह विवक्षा न स्यात् तर्हि द्वन्द्वस्य प्राप्तिरेव न स्यात्। प्राप्तौ सत्यां निषेधः द्वन्द्व प्रतिषेध विषयेपि
यच्चिन्त्यते द्विवचन बहुवचन विषये यच्चिन्त्यते एवं वचन लोभ विषये यच्चिन्त्यते तत् अनेन समाधानं भवति सह विवक्षायाम् एकशेष का सह विवक्षा द्वियुगपद विवक्षायाम् एक शेषेण भवितव्यम् एक कालावच्छेदेन विवक्षा भवति तात्पर्यं किं सविवक्षायाः अत्र कैयटः एतस्य सविवक्षा शब्दस्य व्याख्यानं विददाति एकैकस्य अनेकार्थाभिधानात् द्विवचन बहुवचनान्तानाम् एव एकशेषः अत्र एक प्रत्येकं शब्दः अनेकान् अर्थान् कथयति इयमेव तत्र युगपद अधिकरण वचनता एतस्यैव नाम भवति सर्वेषाम् अर्थानां सर्वैः शब्दैः युगपद बोधनेच्छा एव अत्र सविवक्षा इत्यस्य तात्पर्यं वर्तते यदा सर्वेषाम् अर्थानां प्राप्तिर्भवति तदा दोषः नास्ति तदा इत्थं वक्तुं शक्यते न तर्हि इदानीम् इदं भवति वृक्षस्य वृक्षस्य वृक्षौ वृक्षस्य वृक्षस्य वृक्षाः अधुना भवान् प्रतिपादयति सर्वत्र यद् द्विविवक्षायां प्रत्यर्थं शब्दनिवेश इति कृत्वा चेत् द्वौ अर्थौ भवतः तत्र द्वौ वृक्षौ भवतः तयोः बोधनाय तत्र वृक्षस्य वृक्षस्य इति वृक्षौ तत्र त्रयः अधिकाः वृक्षाः सन्ति तेषां बोधनाय प्रत्येकं प्रत्यर्थं शब्दनिवेश इति रीत्या वृक्षस्य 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 एवं वृक्षाः इति बहुवचनस्य प्राप्तिर्भवति किन्तु यदा सह विवक्षा इत्युच्यते अर्थात् सर्वेपि शब्दाः सर्वेषाम् अर्थानां वाचकाः भवन्ति सर्वेषाम् अर्थानां सर्वैः शब्दैः युगपद्बोधनेच्छया यत्र इच्छा यत् भवति तत्र सविवक्षा भवति उच्यते नैतत् सहविवक्षायां भवति अत्र सहविवक्षायाम् एतत् न भवति भवतु न भवतु अथापि निर्दर्शयितुं बुद्धिरेवं निर्देशयितव्यम् तत्र सहविवक्षायां तत्र अयं निर्देशः भविष्यति यदा तत्र द्वयोः वृक्षयोः कथनम् अपेक्षते तदा वृक्षौ वृक्षौ इति प्राप्तिर्भवति एकः वृक्षौ इति शब्दः शिष्यते अन्यः लुप्यते यदा बहुत्वस्य कथनस्य आवश्यकता भवति तो प्रत्येकं शब्दः बहुत्वं कथयति वृक्षाश्च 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 एकस्य शेषे अन्येषां लोपे वृक्षाः इति भवति एवं सविवक्षायां तत्र वृक्षौ वृक्षौ इति बहुविवक्षां वृक्षाः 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 इति एवं सर्वे शब्दाः बहुत्वस्य वाचकाः सर्वे शब्दाः द्वित्वसभावाचकाः भवन्ति तदा तत्र द्वन्द्वस्य प्राप्तौ स्यां समासे च अकृते तत्र एकशेषः भवति एव उच्यते यदाप्युच्यते द्वन्द्वप्रतिषेधश्च वक्तव्यः द्वन्द्वप्रतिषेधः करणीयः हेतु द्वन्द्वः तत्र प्राप्नुयात् तस्य विशेष समाधानं यद्यपि तत्रैव कृतं तदेव समाधानं तत्र स्मार्यते भगवता भाष्यकारेण उच्यते नैष दोषः अनवकाशः एकशेषः द्वन्द्वं बाधिष्यते तत्र द्वन्द्वः सावकाशः विरूप विषये स्वरूप विषये तत्र एकशेषः अनवकाशः स्वविषये अनवकाशः एकशेषः बाधत्वात् द्वन्द्वं बाधिष्यते ननु चोक्तं सावकाशः एकशेषः कोऽवकाशः तिङन्तानाम् अवकाशः अर्थात् तत्र एकशेषः सावकाशः भवति यदा सावकाशः भवति तर्हि परत्वात् तत्र द्वन्द्वसमासस्य एकशेषो न भवेत् तत्कथम् उच्यते तिङन्तानाम् अवकाशः कोऽवकाशः
तिगन्तानि अवकाशः न तिगन्तानि एक शेषारंभं प्रयोजयन्ति। किं कारणं? यथा यथा जातीयकान्तं द्वितीयस्य पदस्य प्रयोग सामर्थ्यमस्ति तथा जातीयकानाम् एकशेषः। तात्पर्यं किमस्ति? यत् उच्यते तिगन्तानि अवकाशः तत् उचितं नास्ति। यतोहि तिगन्तानि एक शेषारंभं प्रयोजनं तात् तिगन्त विषये एक शेषा भवत्येव नहीं। किं कारणं? यथा जातीयकानां द्वितीयस्य पदस्य प्रयोग सामर्थ्यमस्ति। यथा जातीयकानां द्वितीयस्य पदस्य प्रयोग सामर्थ्यमस्ति। यथा जातीयकानां अर्थात द्रव्यवाचिनां तत्र क्रिया असत्ववाची भवति, वाचिनी भवति। द्रव्यं तत्र सत्ववाचकं भवति। यथा जातीयकानां द्रव्यवाचिनां द्वितीयस्य पदस्य प्रयोगे सामर्थ्यम् अस्ति। अतः तथा जातीयकानाम् एक शेषा तेषाम् एक शेषा भवति। न च तिगन्तानां द्वितीयस्य पद प्रयोग सामर्थ्यम् अस्ति। पचति इत्युच्यते चेत् तेनैव पाकक्रिया सम्यक्तया कथ्यते। तदर्थं तस्याः पाकक्रियायाः कथनाय द्वितीयस्य पचति शब्दस्य प्रयोगस्य आपत्तिर्न भवितुमर्हति। अतएव भाष्यकारः कथयति न च तिगन्तानां द्वितीयस्य पदस्य प्रयोग सामर्थ्यम् अस्ति। किं कारणम्? एका ही क्रिया एकैव भवति। तो एकेन उक्तत्वात् तस्य अर्थस्य द्वितीयस्य प्रयोगेण न भवितव्यम्। यदा एकेनैव शब्देन तो क्रियारूपः अर्थः उच्यते तदा तस्यैव कथयनाय द्वितीयस्य प्रयोगस्य आपत्तिर्न भवितुमर्हति। अर्थात् यदा रामस्य इति रामो इति क्रियते तथा पचति इति पचता एवं न भवति। कथं? यतो क्रिया एक तत्र प्रथमेन उक्ता, प्रथमेन पदेन पचति इत्यादिना उक्ता, पुनः तस्य कथनाय अपरस्य पचति इति प्रयोगस्य कथनं न भवितुमर्हति। कथम्? उक्तार्थानाम् अप्रयोगः। यदा क्रिया प्रथमेनैव पदेन पचति इत्यादिना उक्ता वर्तते पुनः तस्याः क्रियायाः कथनाय द्वितीयस्य पचति इति प्रयोगस्य आपत्तिर्न भवितुमर्हति। तत्र प्रश्नः भवति यदि तर्हि एका क्रिया द्विवचन बहुवचनानि सिद्ध्यन्ति पचतः पचन्ति। यदा क्रिया एकैव वर्तते तो पचति इत्यादि नैव यदा सा क्रिया उक्ता भवेत् तर्हि केवलं सर्वत्र पचति इत्यादि रूपमेव प्रयुक्तं भवेत्। पचतः पचन्ति इत्यादि रूपाणि तत्र अप्रयुक्तान्येव स्युः। तर्हि कथं पचतः पचन्ति इत्यादि रूपाणां तत्र प्रयोगापत्तिः स्यात् इति प्रश्नः। अत्रोच्यते नैतानि क्रियापेक्षाणि। अत्र पचतः पचन्ति इत्यादि ये प्रयोगाः भवन्ति तानि क्रियानिष्ठं बहुत्वं क्रियानिष्ठं द्वित्वम् आदाय तत्र पचतः पचन्ति इत्यादि प्रयोगाः न भवन्ति। नैतानि क्रियापेक्षाणि किं तर्हि साधनापेक्षाणि। अर्थात कर्तरि यदा प्रत्ययः भवति, कर्मणि प्रत्ययः भवति, भावे प्रत्ययः भवति तदैव तत्र एकत्वं द्वित्वं बहुत्वं भाषते। अतएव भावे प्रत्ययः क्रियैः उच्यते। तत्र केवलं साधुत्वाय एकवचनमेव भवति, तत्राय प्रथम पुरुषः एव भवति। अतएव भावे प्रत्यये केवलम् एकम् एव रूपं भवति। यथा भूयते, बभूव, बभूवे, भविता, तत्र भविष्यते एवं रूपेण एकः एव प्रयोगः भवति सर्वत्र। किन्तु यदा कर्माणि बहूनि भवन्ति, कर्तारः बहवः भवन्ति, तो कर्तरि कर्मणि च प्रयोगे सति एकत्वं द्वित्वं बहुत्वं सर्वं तत्र भासते। तो कर्तनिष्ठं यत् एकत्वं
तस्यैवाचकं तत्र ति इति तस् इति झि इति एकः कर्ता चेत् तर्हि ति भवति, द्वौ कर्तारौ चेत् तर्हि तस् भवति, त्रयः कर्तारः सन्ति चेत् तत्र झि भवति, तेन पचति पचतः पचन्ति इत्यादि रूपं सिद्ध्यति। एवं कर्मणि यदा लकारः तदा एकं कर्म उच्यते तर्हि ता इति भवति, पच्यते इति। यदा द्वौ कर्माणौ या द्वे कर्मणि यदा भवतः तदा द्वे कर्मणि यदा भवतः तर्हि पच्येते इति भवति। बहूनि कर्माणि भवन्ति चेत् पच्यन्ते इति भवति। फलं पच्यते, फले पच्येते, फलानि पच्यन्ते। तो एवं साधनापेक्षाणि तत्र कर्तुः एकत्वे एकवचनं, कर्तुः द्वित्वे द्विवचनं, कर्तुः बहुत्वे बहुवचनं, कर्मणः एकत्वे एकवचनं, कर्मणोः एकत्वे द्वित्वे द्विवचनं, कर्मणां बहुत्वे बहुवचनम्। एवं तत्र स्थितिर्भवति। नैतानि क्रियापेक्षाणि किं तर्हि साधनापेक्षाणि इति भाष्यकारः प्रतिपादितवान्। अन्या रीत्या तृतीयः पक्षोऽपि स्वरूपाणाम् एकशेष एक विभक्तो इति विषये स्वीकर्तुं शक्यते। अपरोऽपि कश्चन पक्षः स्वीकृतः भवितुमर्हति न वा इति विषये पुनः प्रश्नः भवति। तस्मिन् विषये भाष्यकारः कथयति प्रथमः पक्षोऽपि भवितुमर्हति अथवा पुनरस्तु एक विभक्तौ, अर्थात् समान एक शब्दः अत्र तुल्यार्थी भवति यथा पूर्वं प्रतिपादितमासीत्। अत्र समुदायात् एक विभक्तौ विषय समान विभक्तौ ज्ञानि स्वरूपाणि एव दृष्टानि सन्ति, तेषाम् एकः शेषः भवति, अन्ये लुप्यन्ते। एतस्मिन् विषयेपि अनेके दोषाः तत्र दत्ताः आसन्, तेषां निराकरणम् अपेक्षते। अत्र तं दोषमेव पूर्वं स्मारयति। ननु चोक्तम् एक विभक्तौ चेत् न चेत् न अभावात् विभक्तेः, विभक्तेः अभावात् अत्र एक वचनं न भवितुमर्हति इति पूर्वं प्रथम पक्षे दोष विषये एतच्चिन्तनं जातम्। अत्र एक विभक्तो चेत् न अभावात् विभक्तेः, विभक्तो चेत् तन्न इति कारणम् अभावात् विभक्तेः समुदायात् विभक्त्युत्पत्ति न भवितुमर्हति। कथं न भवितुमर्हति? अप्रातिपदिकत्वात्। अप्रातिपदिकत्वात् अर्थात् तस्य प्रातिपदिक संज्ञा न भवितुमर्हति। कथं न प्रातिपदिक संज्ञा भवितुमर्हति? तत्र एतस्मिन् विषये प्रतिपादितं यत् अर्थवतां प्रातिपदिक संज्ञा भवति। अत्र उच्यते यत् अत्र प्रातिपदिक संज्ञा न भवति, समुदायात् परा विभक्तिरस्ति, किन्तु अत्र न भवितुमर्हति अभावात् विभक्तेः अभावात्, न समुदायात् परा विभक्तिर्भवति। तत्र कथम् अत्र स्यात्? अत्र यतोहि प्रत्येकं विभक्त्युत्पत्ति ज्ञाप्रातिपदिकात् इत्यस्य अधिकारस्वात्, न तु समुदायात् विभक्तिः। कथम् अप्रातिपदिकात् इति रूपेण तत्र दोषः दत्तः आसीत्। तस्य विषये भाष्यकारः कथयति नैष दोषः परिहृतम् एतत् अर्थवत् प्रातिपदिकम् इति प्रातिपदिक संज्ञा भविष्यति, यतोहि अर्थवत् ये अर्थवन्तः ये शब्दाः सन्ति तेषां प्रातिपदिक संज्ञा भवति। तस्य विषये भी तत्र आक्षेपः कृतः। ननु चोक्तं
नियमान् न प्राप्नोति समुदायानां समास ग्रहणं नियमार्थम् यतो हि तत्र कृतज्ञ समासः सूत्रे समास ग्रहण नियमार्थं भवति। यत्र संघाते पूर्वभागः पदं तस्य प्रातिपदिक संज्ञा तर्हि समासस्यैव तेन वाक्यस्य न। यत्र संघाते पूर्वभागः पदं उत्तरस्तु प्रत्ययो न तस्य प्रातिपदिक संज्ञा तर्हि समासस्यैव तेन वाक्यस्य न इति समास ग्रहण नियम विषय तत्र दत्तमासीत्। अत्र अर्थवत् समुदायानां समास ग्रहणं नियमार्थं भवति। तेन अत्र अर्थवत् समुदायः वर्तते, समासस्य सूत्रे नास्ति, फलतः एतस्य प्रातिपदिक संज्ञा न भवितुमर्हति। एतस्य समाधानं भाष्यकारः प्रस्तौति। नैष दोषः तुल्य जातीयस्य नियमः भवति। तुल्य जाति इत्यस्य किं तात्पर्यम्? कैयटः एतस्य विषये प्रतिपादयति। अवयवानां समुदायार्थतन्त्रता समुदाय विभक्त्यैव अवयवार्थस्य संख्यावगमात् पृथक् अवयवेभ्यः विभक्तिर्नोत्पद्यते। अर्थात अवयवानां समुदायार्थतन्त्रत्वात् यदा अवयव समुदायार्थतन्त्राः भवन्ति अर्थात समुदायेन अवयवार्थानां प्रतीतिः भवति तदा समुदायः अर्थवान् भवति। समुदायात् विभक्त्या भवति, विभक्तिर्भवति। तो समुदाय विभक्त्यैव अवयवार्थनिष्ठाया संख्या तस्य ज्ञानं भवति। फलतः तत्र पृथक् अवयवविभक्तिर्न भवति इति समुदाय तुल्य जाति इत्यस्य नियमः वर्तते। विरूप समुदायः भवति तत्र सुबन्तानां द्वन्द्ववचनेन अयं न्यायः बाध्यते। तत्र द्वन्द्व समुदाय तब अवयवेभ्यः एव विभक्त्युत्पत्तिर्जायते। सुबन्तानां यद् वर्तते कथं जातीयकानां समासः सुबन्तानाम् इत्यस्य किं तात्पर्यं? यत्र सुबन्तानाम् एक शेषः भवति, समासः भवति, किन्तु कुत्रचित् एवमपि स्थितिर्यस्ति यत् पदद्वये समासोद्देश्यके एकं सुबन्तं भवति अपरं सुबन्तं न भवति। यथा कुम्भकारः इत्यत्र कुम्भ अम्कार अत्र गतिकारको पदानां कृद्भिः सह समासनं प्राक् सुबुत्पत्तेः इति रीत्या तत्र सुबुत्पत्तेः प्रागेव तत्र समासः भवति। तर्हि कथं सुबन्तानां समासः इति तत्र भवति विचारः। तत्रोच्यते पूर्वपदं तत्र सुबन्तमेव इति तदपेक्षया सुबन्तानामेव समासः इति वक्तुं शक्यते। अन्यथा तत्र न लोपादिपदकार्याणि न स्युः इति तत्र प्रतिपादितं। यथा राजानौ इति भवति। राजन औ इत्यवस्थायाम् अत्र परत्वात् नित्यत्वात् उभधा दीर्घे कृते अत्र तत्र औ इत्यत्र राजान औ तत्र राजन औ इत्यत्र परस्य दीर्घे कृते राजान औ इति अत्र वैरूप्या तत्र एक शेषः न भवितुमर्हति। यदि उच्यते विरूपाणां समानार्थानाम् इति सूत्रेण अत्र शेषः भविष्यति अथवा अंतरंगत्वात् तत्र एक शेषः पूर्वं भविष्यति। दीर्घस्तु बहिरंगः अतः दीर्घः न भवितुमर्हति। उपधां तत्र विभक्ति विशेष संबुद्धि शरणस्थान अपेक्षा तस्य बहिरंगत्वं भवति। तदा तु तत्र एवमेव कथनीयं यत्र राजन औ इत्यवस्थायाम् अत्र द्वन्द्वस्य प्राप्तिः अनन्तरं तत्र एकशेषः तं प्रवाद्य अनन्तरं तत्र दीर्घाधिकारी ग्रस्ति राजानु इति सिद्ध्यति। तो तुल्य जातीयस्य नियमः कस्य तुल्य जातीयः? यथा जातीयकानां समासः। कथं जातीयकानां समासः? सुबन्तानां। तो सुबन्तानाम् एक शेषः भवति
अतः तत्र दोषः न भवति, अर्थात अत्र एक विभक्तौ चेत् नाना भावात् विभक्तेः इति विषये चिन्तनं न भवितुमर्हति। अत्र अनयैर्रीत्या तत्र समासः स्यात् इति प्रतिपादितम्। अग्रे तत्र अपरोऽपि दोषः दत्तः भवति। सर्वत्र अपत्यादिषु उपसंख्यानम्, सर्वत्र सर्वेषु पक्षेषु अपत्यादिषु उपसंख्यानं कर्तव्यम्, भिक्षाणां समूहः भैक्षम्। अर्थात अपत्यादि विषयेपि अत्र एकशेषः करणीयः। सर्वत्र अपत्यादिषु उपसंख्यानम् उच्यते। तत्र प्रश्नः भवति, केवलं पञ्चैव पक्षाः उपस्थापिताः आसन्, तो सर्वत्र अपत्यादिषु उपसंख्यानं करणीयमिति षष्ठः पक्षः कथम् अत्र आगतः? एतस्मिन् विषये तत्र कैयटः सर्वमपि विषयं प्रतिपादयति। सः कथयति षट् पक्षा इह उपेक्षिताः पृथक् विभक्तौ परतः एक तत्र षट् पक्षाः इह उपेक्षिताः, अर्थात षट् पक्षाः अत्र कथिताः सन्ति। तत्र प्रथमः पक्षः पृथक् विभक्तौ परतः एकशेषः, द्वितीयः पक्षः एकवचनन्तानां समासे कृते अनन्तरम् एकशेषः इति द्वितीयः पक्षः, समासात् एकस्यां विभक्तौ परतः इति तृतीयः पक्षः, स्वरूप समुदायात् वा विहितायाम् एक विभक्तौ परतः तत्र विभक्त्यन्तानाम् एकशेषः, पंचमः पक्षः प्रातिपदिकानाम् एकशेषः, षष्ठः पक्षः सविवक्षायां प्रत्येकं द्विवचन बहुवचनान्तानाम् एकशेषः इति तत्र षट् पक्षाः अत्र उपस्थापिताः। एतेषु षट् पक्षेषु तत्र समुदायाद् वा विहितायाम् एक विभक्तौ परतः इति पक्षः, अर्थात प्रातिपदिकानां वा एकशेष इति पक्षः, सविवक्षायां वा प्रत्येकं द्विवचन बहुवचनान्तानाम् एकशेष इति पक्षः। एते त्रयः पक्षाः पश्चाद्वर्तिनः स्वीकृताः भवन्ति भाष्यकारेण। तत्र भिक्षाणां समूहः भैक्षम् इत्यत्र एतस्य किं स्वरूपं स्यात्? भिक्षा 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 आम आ, यतोहि अत्र बहुव्यक्षायां अ इति विभक्तिः भवति। तो भिक्षा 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 आम अ इत्यवस्थायां सर्वविधिभ्यः लुक् बलवत्वात् तत्र एकशेषे सति पूर्वं तत्र प्रातिपदिक संज्ञा भवति, सुबोधात् प्रातिपदिके इति लुक् भवति। अत्र विभक्तेः अभावात् एक विभक्तौ परतः अत्र विधीयमानः एक शेषः न प्राप्नुयात्। एवमस्ति तत्र भिक्षा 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 आम अ इत्यत्र पूर्वं तत्र सर्वविधिभ्यो लुक् विधेय बलवत्वात् प्रातिपदिक संज्ञां जातायां पूर्वं लुक् भवति। अनन्तरम् अत्र एक विभक्तौ परतः इत्युच्यते, यः सर्वेषां तत्र विभक्तेः लुक् सति विभक्तेः परतायाः अभावात् अत्र एक शेषः न प्राप्नोति। चेदुच्यते प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण अत्र तत्र प्रत्ययं तां विभक्तिमादाय एक विभक्तौ परतः इति मत्वा अत्र एक शेषः भवति। तदपि न वक्तुं शक्यते। न लुम्ताङ्गस्य लुम्ताशुब्देन लुप्ते तन्निमित्तं कार्यं न स्यात् इति रीत्या अत्र न लुम्ताङ्गस्य इति प्रतिषेधात् अत्र विभक्तिरपि नागमिष्यति। प्रातिपदिकैकशेष पक्षः यदा उच्यते प्रातिपदिकानाम् एकशेषः, तस्मिन् पक्षे ज्ञाप् प्रातिपदिकं तस्मात् तद्धिताः इत्यावन्तात् अणिकृते परत्वात् आदिवृद्धौ कृतायां वैरूप्यात् एकशेष अप्रसंगः
यतो हि अत्र यदा प्रातिपदिकानाम् एकशेष इति पक्षः उच्यते तत्र ज्ञाप् प्रातिपदिकात् इत्यस्य तत्र अधिकारः भवति, तत्रैव तद्धिताः अपि विधीयन्ते, स्त्री प्रत्ययाः अपि विधीयन्ते। तदा स्त्रीत्ववीक्षायां पूर्वं तत्र आप स्यात्, अनन्तरम् अण् प्रत्ययः स्यात्, अनन्तरम् आदिवृद्ध्यादिकार्ये कृते सति तत्र वैरूप्यं स्यात्। तदा वैरूप्यं स्यात् अर्थात भिक्ष भिक्ष भैक्ष अ इति स्यात्। तदा अत्र दोषः भविष्यति। कथं दोषः? वैरूप्यात् अत्र एकशेषः न स्यात् इति अयं दोषः तत्र आपते। यदा तु सः विवक्षायां विभक्त्यन्तानाम् एकशेषः इति पक्षः उच्यते तदा नियमः भवति सुबन्तात् तद्धितोत्पत्तिः। सुबन्तात् तद्धितोत्पत्तिः पक्षे अत्र सुबन्त समुदायात् तद्धिताभावात् पूर्वम् एकशेषः भवति, पश्चात् तद्धितः भवति, फलतः तत्र कश्चन दोषः न भवति इति सविवक्षा पक्षस्य तात्पर्यम् आयाति। अत्र सर्वत्र अपत्यादिषु उपसंख्यानम् इत्यत्र सर्वत्र शब्दस्य किं तात्पर्यम् इति विषये भाष्यकारः तस्य अर्थम् अत्र स्पष्टयति। सर्वत्र इत्युच्यते प्रातिपदिकानां चैकशेषसिद्धम्। तो सर्वत्र यत् उच्यते यत् अत्र प्रातिपदिकानां चैकशेषसिद्धम्, अत्र प्रातिपदिकानाम् एकशेषः इति पक्षः एव स्वीकरणीयः स्यात्। तो प्रातिपदिकानाम् एकशेषः इति पक्षः अनैमित्तिकः, तो अन्तरङ्गत्वात् सर्वेभ्यः पूर्वं तत्र एकदेशः एव स्यात्, पश्चात् वृद्धि, अनन्तरं तद्धित् प्रत्ययः, अतः अत्रापि न कश्चन दोषः इति मत्वा अत्र अयं विचारः भवति। अथवा तद्धिते एव पश्चात् उत्पद्यते, पूर्वम् एकशेषः भवति, पश्चात् तद्धितः भवति, तदापि कश्चन दोषः न भवति इति सर्वत्र उच्यते प्रातिपदिकानां चैकशेषसिद्धम् इत्यस्य तात्पर्यं कैयटोपि कथितवान्। अग्रे पुनः विचारः भवति अपत्यादिषु इत्युच्यते बहवश्च अपत्यादयः। अपत्यादि अर्थात अपत्यादि अर्थेषु विधीयमानाः ये प्रत्ययाः तेषां विषये तत्र वर्तते। किन्तु अपत्य प्रत्ययाः अनेके सन्ति। यदा अत्र गर्गस्य अपत्यं बहवः गर्गाः, अत्र किमस्ति? एका प्रकृतिः, बहवश्च ययः, असारूप्यात् एकशेषो न प्राप्नोति। अपत्यादिषु यदा उच्यते बहवश्च अपत्यादयः अर्थात् अपत्यार्थे विधीयमानाः प्रत्ययाः बहवः भवन्ति। यथा गर्गस्य अपत्यं बहवः गर्गाः, अत्र प्रकृतिः एका गर्गरूपा, प्रत्ययस्य तो बहवः भवति य इति। अत्र किं स्यात्? अत्र असारूप्यात् एकशेषः न स्यात्। कथं? यतो प्रत्यर्थं शब्दनिवेशात् यदा बहवः अपत्याः भवन्ति तो बहुषु अपत्येषु बहवः य प्रत्ययाः करणीयाः भवन्ति। तत्र किं स्वरूपं स्यात्? तत्र गर्ग य इति समुदायस्य स्वरूपं भवेत्। अत्र समुदायस्य तद्धितान्तत्वात् तत् प्रातिपदिकसंज्ञा स्यात्। प्रातिपदिकत्वात् तत्र एका विभक्ति या वर्तते तत्र प्रथमस्य यश शब्दस्य प्रकृतिसन्निपातत्वात् अत्र गर्ग शब्दस्य अत्र वैरूप्ये अर्थात् तत्र आदिवृद्धौ सत्यां गार्ग य इति स्यात्। तो अत्र वैरूप्यत्यात् तत्र एकशेषस्य प्राप्तिर्न स्यात्। चेदुच्यते प्रकृति विहाय या शब्दानां सारूप्यात् तत्र एकशेषः भविष्यति तदं तत्प्रतिपादनम् उचितं नास्ति। कथं? यतो विभक्त्युत्पत्तौ तत्र अभ्यन्तरीकृता प्रकृतिः विभक्ति लक्षिता
सारूप्याश्रये एक शेषे तत्र न तत्र तस्य स्वरूपं हातुं शक्यते चेत् अत्र ययां प्रकृतिः अनपेक्ष समुदायार्थः तत्कथं प्रकृतिः वर्ज्येत इति उच्यते तदपि न यतो हि असरसः विवक्षाणां विहत्तानां शेषः इति पक्षः तदा गर्ग या अस या अस इति समुदायः स्यात् एतस्मिन् समुदाये पूर्वस्य गर्ग या अस इति समुदायस्य अत्र शेषः स्यात् अन्येषां लोपः स्यात् तो पूर्वे तो तत्र पूर्वस्य गर्ग या अस इति शब्दस्य प्रकृति सन्निपातात् वैरूप्यम् अत्र स्यात् प्रातिपदिकानाम् एकशेष इति पक्षे तथैव वैरूप्यं स्यात् अतः एकशेषस्य तत्र एकशेषः न भवितुमर्हेत् तदर्थम् अयं यत्नः क्रियते इति विचार्यैव अत्र भगवता भाष्यकारेण प्रतिपादितं यत् तत्र अपत्यादिषु इत्युच्यते बहवश्चापत्यादयः गर्गस्य अपत्यं बहवः गर्गाः एका प्रकृतिर्बहवश्च यः असारूप्यात् एकशेषो न प्राप्नोति इत्यस्य तात्पर्यं वर्तते। पुनः अत्र प्रश्नः भवति ननु च यथै बहवः यः एवं प्रकृतेऽपि बहवः स्युः। भगवान् कथयति यत्र भवतु वीक्षायां प्रकृतिः एका भवति प्रत्ययः अनेके भवन्ति इति कथनम् उचितं न प्रतिभाति। यतो हि यावत्यः प्रकृतयः यावन्तः प्रत्ययाः तावत्यः प्रकृतयोऽपि भविष्यन्ति। ननु च बहवो ययः एवं प्रकृतयो बह्व्यः स्युः। यतो हि एकैकस्य अपत्यस्य प्रकृत्यर्थेन सम्बन्धः भवति फलतः प्रधानभेदे तत्र अप्रधानस्यैव भेद तत्र आवृत्तिर्भवति फलतः गार्ग्य शब्दानाम् अत्र एकशेषः भवितुमर्हेत् इति तत्र मत्वा इति प्रश्नः अत्र उच्यते एवं न भवितुमर्हति चेत् सर्वत्र गार्ग्य इति शब्दस्यैव लोके प्रयोगः स्यात् तदा भवितुमर्हति किन्तु एवं नास्ति। गार्ग्यः गार्ग्यौ गर्गाः इति भवति वात्स्यौ वत्साः इति भवति। अत्र वैरूप्यम् आयाति ये हि दोषः स्यात् गर्गाः वत्साः विदाः उर्वाः इति। यतो हि बहुत्ववीक्षां यदा अय प्रत्ययः य प्रत्ययः भवति तस्य ययोश्च इति सूत्रेण लोपः भवति। तत्र गर्गाः य इति रूपेण तस्य सिद्ध भवति। फलतः अत्रापि वैरूप्यात् एकशेषः न भवितुमर्हेत् इति अत्र विचारः सञ्जातः। एतस्मिन् विषयेऽपि भाष्यकारः कथयति मा भूतेवं भवतु नाम एवं न स्यात्। अपरः तत्र विचारः दीयते अयन्तं यद् बहुषु ययन्तं यद् बहुषु इत्येवं भविष्यति। तो अत्र एतस्य तात्पर्यं किम्? अयन्तं यद् बहुषु ययन्तं यद् बहुषु एतस्य किं तात्पर्यम्? अत्र कैयटः कथयति तेनैव चेत् कृतं बहुत्वम् इत्यपि तदन्तेन इति व्याख्यायते। अत्र अयन्तं यद् बहुषु अर्थात बहुत्ववीक्षां यत्र अयन्त शब्दः भवति एवं बहुत्ववीक्षां यदा ययन्त इति शब्दः भवति तत्र तेषां तत्र एकशेषः एव करणीयः। एतस्मिन् विषये पुनः आक्षेपः भवति ननु चोक्तं नैवं शक्यम् इहि दोषः स्यात् काश्यप प्रतिकृतयः काश्यपः अत्र दोषः भवति। अर्थात एकस्मिन् कश्यपापत्ये तत्र अय प्रत्यय कृते सति तत् प्रतिकृति बहुत्वे
काश्यप शब्दानाम एक शेषे कृते तद अयंतम बहुषु वर्तते अतः अत्र लुक् प्रसंगः एवं एतस्य काश्यप प्रतिकृतः काश्यपः इत्यस्य तात्पर्यं कैयटः कथितवान्। एतत् समाधानं भवति नैष दोषः लौकिकस्य तत्र गोत्रस्य ग्रहणं न चैतत् लौकिकं गोत्रम्, अर्थात काश्यप प्रतिकृतयः काश्यपाः अत्र लौकिकस्य गोत्रस्य ग्रहणं वर्तते न च एतत् लौकिकं गोत्रम्, किन्तु अपत्यादिषु अर्थेषु यत्र गोत्र शब्दस्य ग्रहणं वर्तते तत्र पारिभाषिकं गोत्र पारिभाषिकः गोत्र शब्दः अत्र वर्तते। तत्र च काश्यपस्य प्रतिकृतयः काश्यपाः अत्र लौकिकं गोत्रं, किंच लौकिकं किंच पारिभाषिकं तावद्विचार्यते। तत्र पारिभाषिकं गोत्रं भवति अपत्य प्रभृति गोत्रम्। तत्र गोत्र शब्दस्य विषये तत्र सूत्रकारः स्वयमेव गोत्र शब्दस्य परिभाषा तत्र दत्ता वर्तते। सः तत्र अपत्यम पौत्र प्रभृति गोत्रम, पौत्र प्रभृति अपत्यम पौत्र प्रभृति अपत्यम गोत्रम इति गोत्र शब्दस्य तत्र परिभाषा दत्ता वर्तते सिद्धान्त तत्र सूत्रे। तत्र च गोत्र शब्दः अपत्यम पौत्र प्रभृति तत्र यस्मिन् गोत्रे ये उत्पन्नाः ते सर्वे तत्र गोत्रधारिणः भवन्ति, न तु पौत्र प्रभृति एव गोत्र शब्दस्य तत्र उल्लेखः क्रियते। तत्र अपत्यादि विषये तत्र पारिभाषिक गोत्र शब्दः काश्यप प्रतिकृतयः काश्यपा इत्यत्र लौकिक गोत्र शब्दः प्रयुक्तः वर्तते। अतः उभयत्र तत्र भिन्नता अस्ति। फलतः तद्रीत्या समाधानो न भवितुमर्हति। फलतः अत्र कश्चन अपरोपि विचारः करणीयः। तत्र भगवान् भाष्यकारः कथयति अथवा पुनरस्तु एका प्रकृतिः बहवश्चय्ययः, एका प्रकृतिर्भवतु प्रत्ययः तत्र बहवः भवन्तु। अत्र पुनः तद्दोषं स्मारयति ननु चोक्तम् अस अरूप्यात् अत्र एकशेषः न प्राप्नोति। एतस्य समाधानं वदति सिद्धं तु समानार्थानाम् एकशेषवचनात्, स्वरूपाणां समानार्थानाम् एकशेषः भवति। तेन अत्र समानार्थकत्वं तु अस्त्येव। फलतः समानार्थकानाम् एकशेषः इति पक्षे अत्र भवितुमर्हति। एतत् समाधानं तत्र व्याख्यानं च विदधाति प्रदीपकारः सत्यपि प्रकृति सन्निपाते कृते एकस्य वैरूप्ये। तत्र प्रकृति सन्निपात कृते एकस्य वैरूप्ये सत्यपि सर्वेषां प्रकृत्यर्थ विशिष्टापत्याभिधायित्वात् अत्र समानार्थकत्वमस्ति। फलतः तत्र एकशेषः भवति। एवं रीत्या तत्र समाधानं दत्तं वर्तते। अग्रे पुनः उच्यते चेत् समानार्थानाम् एकशेषः इति भवान् कथयति। तर्हि अक्षाः पादाः माषाः अत्र दोषः स्यात्। यतोहि अक्षाः अक्षरशब्दः तत्र भिन्न भिन्न अक्ष तत्र अर्थस्य वाचकः भवति। एवं पादशब्दोऽपि भिन्न भिन्नस्य अर्थस्य वाचकः वर्तते। माष शब्दोऽपि तथैव वर्तते। एतेषामपि भिन्नार्थानां कथम एकशेषः स्यात्। एकशेषः तत् उच्यते। अत्र कथ्यते
नानार्थानामपि स्वरूपाणाम् समानार्थानां विरूपाणाम् अथ च नानार्थकानां स्वरूपाणामपि एकशेषः भवति। नानार्थानामपि स्वरूपाणां नानार्थानामपि स्वरूपाणाम् एकशेषः वक्तव्यः। एवमेव एकार्थानां विरूपाणाम् एकशेषः वक्तव्यः। यथा वक्रदण्डश्च कुटिलदण्डश्च। अत्र वक्रदण्डस्य यः अर्थः कुटिलदण्डस्य सैव अर्थः। फलतः अत्र वक्रदण्डौ इति भवति। कदाचित् वक्रदण्ड इति शब्दस्य शेषः तदा वक्रदण्डौ इति भवति। कदाचित् कुटिलदण्डौ इत्यस्य शेषः तथा कुटिलदण्डौ इत्यपि। एवमेव स्वरभिन्नानां यस्योत्तरस्वरविधिः इति अपरमपि वार्तिकं वर्तते। स्वरभिन्नानां यस्य उत्तरः स्वरविधिः तस्य एकशेषः वक्तव्यः। अत्र नानार्थकानां स्वरूपाणां तस्य कस्य एकशेषः स्यात् तत्र उच्यते यस्वरभिन्नानां यस्योत्तरः स्वरविधिः तस्य एकशेषः वक्तव्यः। यस्योत्तरः स्वरविधिः। यथा अक्षश्च अक्षस् इति अक्षौ मीमांसकश्च मीमांसकश्च मीमांसकौ। अत्र कथं स्वरविधि विषय ज्ञानं स्यात्। अत्र यः देवनाक्षवाची अक्षशब्दः वर्तते सः तत्र अश धातु अत्र सप्रत्ययः। तो सप्रत्ययान्तत्वात् अत्र अक्षवाची तत्र देवनाक्षवाची अक्षशब्दः अन्तोदात्तः भवति। किन्तु द्वितीयः अक्षशब्दः सः घयन्तत्वात् आद्युदात्तः भवति। नित्याद्रि नित्यम् इति सूत्रे। एवं मीमांसक शब्दः एकः मीमांसक शब्दः डबुल प्रत्ययान्तः एकश्च वूय प्रत्ययान्तः। तो यह डबुल प्रत्ययान्तः मीमांसक शब्दः सः मध्योदात्तः भवति। और द्वितीयः यः मीमांसक शब्दः मीमांसकम् अधीतेति मीमांसकः मीमांसाम् अधीतेति मीमांसकः तत्र क्रमादिभ्यो वूय इति तत्र वूय प्रत्ययः प्राप्नोति। तो समीमांसक शब्दः नित्याद्रि नित्यं सूत्रेण आद्युदात्तः भवति। अत्र स्वर भिन्नता वर्तते। तो स्वर भिन्नता है तत्सत्वात् यस्य उत्तरः स्वरः यस्य उत्तरः स्वरः भवति अर्थात् यः अन्तोदात्तः भवति तस्य एकशेषः। एवं रीत्या अत्रापि समाधानं तथा जातम्। अग्रे तत्र संख्यावाचिनः एकः द्वौ त्रयः चत्वारः पञ्च अत्र एकशेषः भवति न वा भवति तद् कीदृशः विचारः इति विषये वयं तत्र अग्रे चिन्तनं करिष्यामः। अधुना अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतम्।